सरस्वती आदित्यायदिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवामि पतयो नित्यं दिशा च पतये नमः नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमोहितकृते नित्यं धर्माय तपना य च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्त लोकेश नमस्ते सप्तसप्तये तस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्यायानिश एतन्याधिक्यनामानि मया

आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दिति सम्भवा नमो दिशा च पतये नमः नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायांशवे नमः हितकृते नित्यं धर्माय तपनाय च हरये हरिताश्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै हि नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्वभू सुताय च भीमजाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपौत्राय नमो निश एतन्यादित्यनाम सर्वकामेव सुव्रता सर्वकामेव सुव्रता सर्वकामेव सुव्रता नमः सूर्याय नित्याय रवये कार्यभानवे भास्कराय मतङ्गाय मार्ताण्डाय विवस्वते आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवा तयो नित्यं दिशां च पतये नमः नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमोहितकृते नित्यं धर्माय तपनो हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये एकस्मै हि नमस्तुभ्यं एकचक्ररथाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व चाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपौत्राय नमो लक्ष्यायानिश एतन्यादिक्यनाय सर्वकामे वसुव्रता सर्वकामेव सुव्रता नमस् ती आदित्याय आदिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दिति तयो नित्यं दिशा च पतये नमः नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमो हितकृते नित्यं धर्माय तपनाय हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये तस्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्यायानिश एतन्यादिक्यनामा सर्वकामेव सुव्रता सर्वकामेव सुव्रता नमस् ते आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवा नमो गोपतयो शां च पतये नमः नमो धात्रे विधात्रे च ने वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमोहितकृते नित्यं धर्माय तपनाय च हरये य विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयं बकाय तथात्मने नमस्ते सप्त लोकेश नमस्ते सप्तसप्तये एकस्मै नमस्तुभ्यम् एकच धाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व य च भीमजाय नमस्तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपुत्राय नमो लक्ष्यायानिश एतन्यादित्य சுகாமிவிராமி நம சூரிய र्ताण्डाय विवस्वते आदित्यादिदेवाय नमस्ते रश्मिमालिने दिवाकराय दीप्ताय अग्नये मिहिराय च प्रभाकराय मित्राय नमस्ते दितिसम्भवा नमो गोपतयो नित्यं दिशा च पतये नमः नमो धात्रे विधात्रे च आर्ये वरुणाय च पूष्णे भगाय मित्राय पर्जन्यायां शवे नमः नमोहितकृते नित्यं धर्मा नाय च हरये हरितास्वाय विश्वस्य पतये नमः विष्णवे ब्रह्मणे नित्यं त्रयम्बकाय तथात्मने नमस्ते सप्तलोकेश नमस्ते सप्तसप्तये स्मै नमस्तुभ्यम् एकचक्ररधाय च ज्योतिषां पतये नित्यं सर्वप्राणभृते नमः हिताय सर्व तुभ्यं पावकाय च वै नमः धिषणाय नमो नित्यं नमः कृष्णाय नितदा नमोस्त्वदितिपौत्राय नमो, नमो लक्ष्यायानिषत् एतन्यादित्यन सुव्रता सर्वकामे सुव्रता